योगीश्वरो योगनिधिर्योगिनो योगसंस्थितः मन्दारवाणि वामत्तो मलयाचलवासभुः मन्दारकुसुमप्रज्ञो मन्दमारुतसेवितः महावाचा महावक्षा मनोहरमदार्चितः महान्नदो महाकायो महानेत्रो महाहनुः परिपूज्यो मानदनो मोहनो मोक्षदायकः मित्रो मेधा महोदस्ति महावर्षप्रदायकः भाषको भाष्यशास्त्रज्ञो भानुमान् भानुतैजसः विषग्भवानि पुत्रश्च भवतारणकारणः नीलाम्बरो नीलनिभो नीलग्रीवो निरञ्जनः नेत्रत्रयो निषादज्ञो नानारत्नोपशोभितः रत्नप्रभो रमापुत्रो रमया परितोषितः राजसेव्यो राजधन रणदोर्गन्धमण्डितः श्रवणो रेणुकासेव्यो रजनीधरधारणः ईशानसेव्या ईशानत्रयनाशनः पिडावासो हेमनिभो हैमप्राकारशोभितः हयप्रियो हयग्रीवो हंसो हरिहरात्मजः आडरस्फटिकप्रज्ञो हंसारूढेन सेवितः वनवासो वनाध्यक्षो वामदेवो वराननः वैवस्वतविष्णु